व्यास उवाच ब्रह्मलोकादूर्ध्वभागी सर्वलोकोऽस्ति अश्रुतः मणिद्वीपस एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकस्ततस्मृतः पुरा परां यैवायं कल्पितो मनसेच्छया सर्वादौ निजवासार्थं प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तम गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकस्मृतः नैतत्समं त्रिलोक्यं तु सुन्दरं विद्यते क्वचित् क्षत्रीभूतं त्रिजगतो भवसन्तापनाशकं छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तम बहुयोजन विस्तीर्णो गंभीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्संघटनोत्कीर्णतरङ्गशतसंकुल रत्नाच्छवालुकायुक्तो झषशङ्खसमाकुलः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः नानाध्वजसमायुक्ता नानापूतगतागतैः विराजमानपरितस्तीर रत्नद्रुमो महान् तदुत्तरमयो धातु निर्मितो गगने ततः सप्तयोजनविस्तीर्ण प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः रक्षका निवसन्त्यत्र मोदमानसमन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थं समायान्ति ये देवा जगदीशितुः तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्ष घण्टास्वनसमाकुलः हयहेशाखुराघात बधिरीकृतदिम्मुख गणैखिल किलारावैर्वेत्रहस्तै च ताडिताः सेवका देवसङ्गानां भ्राजन्ति तत्र भूमिपत् तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित् कस्यच्छिद्रूयतेत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिता तदुत्तरं महासारधातु निर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शीयच्छिरः तेजसा स्याच्छतगुणः पूर्वसालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातय सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरं पुष्पयुता सदा फलसमन्विता नवपल्लवसंयुक्ता परसौरभसङ्कुला पनसा बकुलालोध्रा कर्णिकाराश्च शिंशपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गा कट्फलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जघनेफलाः तालास्तमालाः सालाश्च कङ्कोला नागभद्रकाः पुन्नागा पीलवः साल्वका वै कर्पूरशाखिनः अश्वकर्णा हस्तिकर्णा स्तालपर्णाश्च दाढिमाः गणिका बन्धुजीवाश्च
जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः खर्जूरायूथिकास्तालपर्ण्यश्चैव तथेक्षवः क्षीरवृक्षाश्च खदिराश्चिञ्चाभल्लातकास्तथा रुचका कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादि तरुजातीनां वनान्युपवनानि च नानावापि शतैर्युक्तान् एवं सन्ति धराधिप कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविण सर्वे स्निग्धछायास्तरुत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतशुकव्रात सारिकापक्षमारुते हंसपक्षसमुद्भूत वातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवनपूरितं तद्वनोत्तमं सहितं हरिणीयूथैर्धावमानैरितस्ततः नृत्यद्बर्हि कदम्बस्य केकारा वै सुखप्रदै नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालप्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरुणां पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समं ततः तद्वनं रक्षितं राजन् वसन्तेनर्तुनानिशं पुष्पसिंहासनासीनः पुष्पछत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने सुमस्तबककन्दुकैः अतीव रम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वै सांगनैर्गानलूलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मी संयुक्तं कामिकामप्रवर्धनं ताम्रसालादुत्तरत्र सीससालाः प्रकीर्तिता समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिकामध्ये सालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रव संयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्या वाटिकाया नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च द्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्रकारशोभितो एजच्छीतलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यारकूटमयः शुभः
प्राकारो वर्तते राजन् मुनियोजन दैर्घ्यवान् हरिचंदन वृक्षाणां वाटी मध्ये तयोस्मृता सालयोरधिनाथस्तु वर्षर्तुर्मेघवाहन विद्युत्पिंगलनेत्रश्च जीमूतकवच स्मृतः व्रज निर्घोषमुखरश्चेन्द्रधन्मा समं ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणावृतः नभश्रीश्च नभस्य श्री स्वरस्यारस्य मालिनी अम्बादुला निरत् निश्चाभ्रमन्ति मेघयन्तिका वर्षयन्ती चिबुणिका वारिधारा च सम्मताः वर्षर्तोर्द्वादश प्रोक्ता शक्तयो मदविह्वला नवपल्लव वृक्षाश्च नवीनलतिकान्विता हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवासिद्धाश्चै देवी कर्मकारिणः वापी कूपतडागाश्चये देव्यर्थं समर्पिताः ते गणा निवसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मक सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्त शरदृत्तुरनामयः ईशलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनासपरिच्छदा पञ्चलोहमयातग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धिनी कुसुमानि समन्ततः मोदयन्ति गणान् सर्वाणि देवी कर्मकारिणः तत्राधिनाथ सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगणसायुध सर्वान् रागिणो रञ्जयन्नपः सहस्रीश्च सहस्यश्री द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसाल सम्प्रोक्तस्तप्त हाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधारा प्रवर्तनन्ते सहस्रशः याभिर्निपीतपीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथः सम्प्रोक्त शैशिरर्तुर्महोदयः तपःश्रीश्च तपस्य श्री द्वे भार्ये तस्य सम्मते मोदमानसहिताभ्यां वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्न महानन्दसमन्विता साङ्गना परिवारैस्तु सङ्घश परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयसाल कुङ्कुमारुणविग्रह पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालवालाश्च पुष्परागमया स्मृता प्राकारो यस्य रत्नस्य त
तद्रत्न रचिता द्रुमा वनभू पक्षिणैश्चैव रत्नवर्ण जलानि च मंडपा मंडपस्तंभा सरांसि कमलानि च प्राकारे तत्र यद्यत्स्या तत्सर्वं तत्समं भवेत् परिभाषेयमुदिष्टा रत्नसालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात् परो नृपः दिक्पाला निवसन्त्यत्र प्रतिब्रह्माण्डवर्तिनां दिक्पालानां समष्ट्यात्मरूपाः स्फूर्जद्वरायुधाः पूर्वाशायां समुत्तुङ्गशृङ्गा पूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभाचया स्वर्गीयावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतस्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेना परिवृतो राजतेत्र शतक्रतुः देवांगनागणयुता शचितत्र विराजते वह्निकोणे वह्निपुरी वह्निपू सदृशी नृप स्वाहा स्वाधा समायुक्तो वह्निस्तत्र विराजते निजवाहन भूषाढ्यो निजदेवगणैर्वृतः यां याशायां यमपुरी तत्र दण्डधरो महान् स्वभट्टैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वन्तनयोस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षस्यै परिवारितः खड्गधारी स्फुरन्नास्ते निरृतिर्निजशक्तियु वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाझष समारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्ध योगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ति वृद्धिरुद्ध्याधिशक्तिभिः नवाभिर्निधिभिर्युक्तस्तुन्दिलो धननायकः मणिभद्रपूर्णभद्रो मणिमान्मणिकन्धरः मणिभूषो मणिस्रग्नी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियो ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतं मन्युमान्दीप्तनयनो बद्धपृष्ठमहेषुधिः स्फूर्जद्धनुर्वामहस्तोऽधिज्य धन्मभिरावृतः स्वस्समानैरसङ्ख्यातरुद्रैः शूलवरायुधैः विकृतास्यै करालास्यैर्व मद्वह्निभिरास्यतः दशहस्तैः शतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अनन्तरिक्षचराये च ये च भूमिचरा स्मृता रुद्राध्याये स्मृता रुद्रास्तैः सर्वैश्च समावृतः रुद्राणी कोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्ट
डामर्यादि गणावृतः वीरभद्रादि सहितो रुद्रो राजन् विराजते। मुण्डमालाधरो नागवलयो नागकन्धरः व्याघ्रचर्म परिधानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्ग प्रमथादि गणावृतः निनदड्डमरुध्वनैर्बथिरीकृतन्दिमुखः अट्टहासास्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्घसमाविष्टो भूतावासो महेश्वरः। ईशानादिक्पति सोऽयं नाम्ना चेशान एव च। इति श्रीदेवी भागवते महापुराणे द्वादशस्कन्धे मणिद्वीपवर्णनम् नाम दशमोऽध्यायः सम्पूर्णम्।